ಸನ್ನಿಧಾನಗಳವರು ಮಹಾಶಿವನ ದೇವಸ್ಥಾನಕ್ಕೆ ಪ್ರವೇಶಿಸಿ ಅಲ್ಲಿನ ಶಿವನಿಗೆ ಅಭಿಷೇಕ ಹಾಗೂ ಅಲಂಕಾರ ಮಾಡಿ ಪೂಜೆಯನ್ನು ಸಲ್ಲಿಸಿದರು. नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनान्मनाय नमः शुक्रमसिज्योतिरसितेजोसिदेवो वस्सवितात्पुनः त्वच्छद्रेण वसा सूर्यस्य रश्मिभिः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु ऋताजते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वध्ये मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः मा भवन्तु नः तत्पुरुषाय विद्महे देवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनश्चिवाः सर्वाः सन्तु सर्वाः अग्नेरेतश्चन्द्रगं हिरण्यम् अतिप्रयच्छन्दुरितिन्तरेयं याः फलिनेर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं हसः शंभवे नमः। ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यव उतो तैषवे नमः भ्यामते नमः या तैवतमा शिवं बभोवते धनो शिवा शरव्या या तवतया नो रुद्रमृडया या ते रुद्र शिवा तनोरघोरा पापकाशिनी तया नस्तपाशन्तमया गृशन्ताभिचकशेः यामिशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वागनिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक अहेकश्च सर्वान् जम्भयन् सर्वान् धान्यः सौयस्ताम्रो अरुणौत बभ्रः सुमङ्गलः मागुं रुद्रा असौयावसर्पति नीलग्रेवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रेवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयोरार्त्नयोर्ज्यां याश्च ते हस्तैषवः पराता भगवो वप अवतत्यधनुस्त्वगुं सहस्राक्षशते शुधे निशेर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतुर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया भुजा मस्ते अस्त्वायुधाजानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुधिस्तवारे अस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो पशूनां पतये नमो नमः सस्पिञ्जराय त्विषेमते पथीनां पतये नमो नमो बभ्लुषाय अन्नानां पतये नमो नमो हरिकेशायोपवेतने पुष्टानां पतये नमो नमो भवस्य हेनां पतये नमो नमो भुवन्तये वारिवस्कृताय उषधि पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः कृत्स्नवेताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आनीलग्रीवाय च शतिकण्ठाय च नकपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च शिपिविष्टाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शिभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च
खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोथिने च नमो बिल्मिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शवे च युधिने च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वृष्याय नमो मेघ्याय च विद्युत्याय च नम एध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रणरणाय च चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च भैन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकुंशिलाय च क्षयणाय च नमः कपर्दिने च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च नमो हृदयाय च निवेश्प्याय च नमः पागुंसव्याय च रजस्याय च शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आख्यदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेणकेभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अंधसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भैर्मा रोमो येषां किञ्चनाममत याते रुद्रशिवा तनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे च मे यश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्श्च मे निवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे ओषधिश्च मे कृष्णपच्यञ्च मे कृष्णपच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च न कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे यदन्नेनातिरोहते एतावानस्य महिमा अतोऽज्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्धौदयेत् पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत् चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् अजामेकाल्लोहितशुक्लकृष्णां बह्वीं प्रजां जनयन्ते पुंसरूपाम् अजोह्येको षड्वसुरन्तरिक्षसद्धोता वेदतिथिर्दुराणसत् नृषद्वरसदृसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहत् घृतं विमिक्षिरे घृतमस्य योनिर्घृते श्रुतो घृतमुवस्य धामा अनुष्वधमावहमादय वयन्नाम प्रब्रवाम कृतेन अस्मिन् यज्ञे धारयाम नमोभिः उपब्रह्मा शृण्वच्छस्यमानं चतुशृङ्गोऽवमेत् गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे हप्तहस्तासो अस्य विदेवासो घृतमन्वविन्दन् इन्द्र एकगुं सूर्य एकं जजानवेनादेकगस्वधया निष्ठदक्षुः यो देवानां प्रथमं पुरस्ताद् विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भं प्रसजायमानगुं सनो देवः स्मृत्याः संयुनक्तो स्मात्परन्नापरमस्ति किञ्चित् स्मान्नाणीयो न ज्यायोऽस्ति कश्चित् यत्पुण्डरीकं प्रमध्यसग्गस्थं तत्रापि दह्रङ्गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुः तत्त्वन्नारायणः परः
नारायणपरोऽध्याता ध्यानन्नारायणः परः किञ्चिज्जगत्सर्वं दृश्यते श्रूयते दर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकुं समुद्रयन्तं विश्वशम्भुवं पद्मकोशप्रदेकाशकुं हृदयं चाप्यधोमुखम् अधोनिष्ट्याविदस्त्यां तेनाभ्यामुपरिधात् विद्युल्लेखे विभास्वरा निवारशोकवत्तन्वे पीताभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्माप्य वायुराकाशः प्राणो लोकपालः कः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः